ओम श्री महालक्ष्मीये नमः। श्री महालक्ष्मी चतुर्विंशति नाम स्तोत्रम्। देवा ऊचुः नमः श्रियै लोकदात्रै ब्रह्ममात्रे नमो नमः। नमस्ते पद्मनेत्रायै पद्ममुख्यै नमो नमः। प्रसन्नमुखपद्मायै पद्मकान्त्यै नमो नमः। नमो बिल्ववनस्थायै विष्णुपत्न्यै नमो नमः। विचित्रक्षौमधारिण्यै पृथुश्रोणै नमो नमः। पक्वबिल्वफलापीना तुङ्गस्थन्यै नमो नमः। सुरक्तपद्मपत्राभा करपादतले शुभे सुरत्नाङ्गदकेयूर काञ्चीनूपरशोभिते यक्षकर्दमसंलिप्त सर्वाङ्गे कटकोज्ज्वले माङ्गल्याभरणैश्चित्रैर्मुक्ताहारैर्विभूषिते ताटङ्कैरवतंसैश्च शोभमानमुखाम्बुजे पद्महस्ते नमस्तुभ्यं प्रसीद हरिवल्लभे ऋग्यजुस्सामरूपायै विद्यायै ते नमो नमः। प्रसीदास्मान् कृपादृष्टिपातैरालोकयाब्धिजे ये दृष्टास्ते त्वया ब्रह्मा रुद्रेन्द्रत्वं समाप्नुयुः। इति श्रीवराहपुराणे श्रीवेङ्कटाचलमाहात्म्ये नवमोऽध्याये देवादिकृत श्रीलक्ष्मीस्तुतिर्नाम महालक्ष्मीर्चतुर्विंशतिनामस्तोत्रम्। ॐ श्रीमहालक्ष्मीये नमः।